ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात सभो मिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलम्। अद्यतनीयः पाठः वाजस्नेयसंहितायाः चतुर्थोऽध्यायः। अस्मिन् चतुर्थे अध्याये यस्य विषयस्य निरूपणं वर्तते तस्य विज्ञापनं करिष्ये। विशिष्य ये छात्राः शास्त्रीकक्षायां पठन्ति तेषां कृते क्लेशः भवति यत् संस्कृतभाषायां कस्यापि अध्यायस्य सारांशः केन प्रकारेण लिख्यते। तस्मात् तादृशानां छात्राणाम् उपकाराय एष उपक्रमः मदीयः वर्तते। तृतीये अध्याये आधानमन्त्राः, उपस्थानमन्त्राः, बृहत् उपस्थानमन्त्राः, चातुर्मास्यमन्त्राः, पितृसम्बन्धिनः मन्त्राः इति निरूपिताः। इदानीं चतुर्थे अग्निष्टोममन्त्राः विद्यन्ते। सोमयागस्य प्रकृतियागः अग्निष्टोमयागः, तस्य निरूपणं समग्रे अध्याये वर्तते। इदानीं तस्यैव निरूपणं करिष्ये। चतुर्थाध्याय आरभ्य चतुर्थात् अष्टमं यावत् अग्निष्टोममन्त्राः तु क्रमेण निरूपिताः सन्ति। तेषां मन्त्राणां प्रजापतिः ऋषिः। तत्र चतुर्थे यजमानसंस्कारपूर्वकं सोमक्रयमन्त्राः प्राधान्येन उच्यन्ते। अयं भावः, यजमानस्य केचन संस्काराः भवन्ति। संस्कारं विना तस्मिन् यज्ञे अधिकारः न लभ्यते। तस्मात् अधिकार प्राप्त्यर्थं संस्काराः केचन विद्यन्ते। तेषां संस्काराणां यथा केशच्छेदनं, नखादीनां छेदनं, नवनीतलेपनं, स्नानं, वाक्शुद्धिः, वाक्संस्कारः तथा विधाः अनेके संस्काराः अत्र कल्पिताः विद्यन्ते। तथा च सोमक्रयमन्त्राः। अग्निष्टोमयागः सोमयागस्य प्रकृतियागः। सोमसंस्थायाः प्रकृतियागः अग्निष्टोमः। सोमयागे सोमलतायाः विशेषेण प्रयोगो भवति। सा लता सम्प्रति भारते वर्षे किं भारते विश्वस्मिन् न लभ्यते न प्राप्यते। तथापि इमां समस्यां विलोक्य ऋषिणा प्रतिनिधिद्रव्यं कल्पितम्। तस्मात् सोमाभावे पूतिकायाः ग्रहणं भवति। शनैः शनैः पूतिकायाः अपि अलाभः श्रूयते। किं भविष्यति? तस्मात् तस्याः लतायाः प्रतिनिधिद्रव्यस्य वा क्रयणं भवति। पुराकाले खलु हिमालयस्य उपत्यकायां किंवा पाषाणे दूरदेशे सोमलताः भवन्ति स्म। तासां लतानां सञ्चयनं कृत्वा ते जनाः विक्रयणार्थम् आगच्छन्ति स्म। तत्र सोमद्रव्यस्य क्रयणं श्रूयते। तस्मात्
प्रामुख्येन तेपि मन्त्राः अत्र अस्मिन् अध्याये कल्पिताः विद्यन्ते। अत्र प्रथमः मन्त्रः एदमगन्मदेवयजनं पृथिव्या यत्र देवासो अजुखन्त विश्वे रक्षामाभ्यागुंसन्तरन्तो जजुर्भीरायस्पोखेन समिखा मदेम इमा आपः समुमे सन्तु देवीरोखधे त्रायस्वस्वधिते मयि न गुंहि गुंसीः। अयं मन्त्रः प्रथमः मन्त्रः। अयं भावः आ इदम एदम गुणे कृते आ इदम एदम एदम अगन्म आ अगन्म देवयजनम पृथिव्याः देवयजनम अगन्म देवयजनम स्थानं यत् वर्तते तत्र वयं सम्प्राप्ताः आ इदं यज्ञस्थलं यत् वर्तते तत्र वयं सम्प्राप्ताः इदं देवयजन अगन्म वयम् आगताः स्मः। कस्मिन् प्रदेशे कस्मिन् क्षेत्रे यत्र देवासः अजुखन्त विश्वे यत्र विश्वे देवासः विश्वे देवाः सर्वे देवाः इन्द्रादयः सर्वे देवाः अजुसन्त जुषि प्रीति सेवनयोः प्रसन्नाः प्रीताः भवन्ति। यत्र यस्मिन् यज्ञे यज्ञस्थले इन्द्रादयो देवाः प्रीताः प्रसन्नाः भवन्ति विश्वे देवासः। पुनश्च ऋक्सामाभ्यां सन्तरन्तः अयं सोमयागः समुद्रवत् गभीरः वर्तते। तं सोमयागं ऋक्सामाभ्यां सन्तरन्तः संप्लवनं कुर्वतः ऋक्सामाभ्यां यतोहि तो जलमयस्य सागरस्य सन्तरणं नावा भवति नावमाध्यमेन भवति काष्ठमयेन नावमाध्यमेन सन्तरणं क्रियते। परन्तु अस्य समुद्रगम्भीरस्य सोमयागस्य प्लवनं ऋक्सामाभ्यां विद्याभ्यां वेदाभ्यां संभवति। ऋक्सामाभ्यां सन्तरन्तः जजुर्भीरायस्पोखेन समिखा मदेम जजुर्भिः पुनश्च जजुर्भिः त्रिभिः वेदैः वेदमन्त्रैः यज्ञस्य समाप्तिर्भवति। पुनश्च तेन याज्ञमाध्यमेन समिषा ईशा अन्येन मदेम तृप्ता भवेम। इमा आपः यः आपः आपः जलानि आप शब्द नित्यं बहुवचनान्तः स च स्त्रीलिङ्गे प्रयुक्तो भवति। तस्मात् इमाः देव्यः आपः देव्यः द्योतनात्मिकाः आपः जलानि किं समूमे सन्तु समू कल्याणयोग्याः कल्याणकारिण्यः सन्तु। पुनश्च हे ओखधे त्रायस्व एनं माहिंसेः हे ओषधे दीक्षा तपसो त्रायस्व स्वधिते मयि न गुंहि गुंसेः माहिंसेः कुश त्वं यजमानं त्रायस्व छुडात रक्षस्व यत् कचकर्तनं भवति तत् तस्मिन् काले प्रायेण नापितस्य प्रमादेन वा केनचित् कारणेन वा छुडया घातः भवति शिरसि व्रणो जायते। तस्मात् तद्वारणा अत्र प्रार्थना वर्तते छुडाद रक्षस्व स्वधिते एनं यजमानं माहिंसेः। द्वितीयः मन्त्रः आपो अस्मान् मातरः सुन्धयन्तु घृतेन नो घृतप्वः पुनन्तु विश्वगुंहिरिप्रं प्रवहन्ति देवी रुदिराभ्यः शुचिरापूत एमि दीक्षा तपसोस्तनोरसितान्त्वा शिवा गुंसग्मां परिदधे भद्रं वर्णं पुष्यन्न।
आपो अस्मान् मातरः आपः जलानि पुनः येन जलेन यजमानस्य संस्कारः भवति स्नाति स्नानं करोति यजमानः जलेन तस्मात् आपः असमानमातरः शुन्धयन्तु यथा माता निर्माणं करोति तद्वदेव एतः आपः निर्मात्र्यः तः अस्मान् शोधयन्तु पापात् रक्षन्तु पुनश्च विश्वं हि रिप्रं प्रवहन्ति देवीरुदिदाभ्याः शुचिरापूतैर्मि रिप्रं पापं प्रवहन्ति समग्रं सम्पूर्णं पापं प्रवहन्ति समापयन्ति तस्मात् दीक्षात पुनः क्षौममस्य वस्त्रस्य धारणं स्नानं कृत्वा तद्वस्त्रं धारयति यत् दीक्षातपसः यत् इदं क्षौमवस्त्रं तपोवस्त्रं वर्तते तपसः वस्त्रमस्ति महता परिश्रमेण तो केनचित् कारणेन वा निर्मितं वर्तते साधितं वर्तते तस्मात् दीक्षा तपसोस्तनूरसि तान् त्वा शिवांशगमां परिदधे भद्रं वर्णं पुक्षन् नवीन वस्त्रधारणेन मनुष्यस्य विशिष्टः संस्कारः जायते तस्मात् सर्वत्र यज्ञादौ तो आहतं वस्त्रं धारयेत् नूतनम् आहतं वस्त्रम् आहतवस्त्रस्य विशेषेण प्रयोगः भवति संस्कारमध्ये तस्मात् शिवां सगमां परिदधे शिवां कल्याणकारिणीं सगमां परिदधे भद्रं वर्णं द्वयोऽपि शब्द शिवां अपि शब्दयोः सुखवाचकत्वात् अत्यन्त सुखं शिवां सगमां लिखति अत्र महीधरः द्वयोः अपि शब्दयोः सुखवाचकत्वात् अतिशयस्य सुखस्य प्राप्तिर्भवति क्षौमवस्त्रेण तस्मात् क्षौमवस्त्रस्य भारते विशिष्टा काचित् प्रतिष्ठा वर्तते पुनः नवनीतस्य लेपनं शरीरे नवनीतलेपनम् अनेन मन्त्रेण क्रियते महीनां पयोषि वर्चोदासि वर्चो मे देहि व्रतस्यासि कनीनकश्चक्षुर्दासि चक्षुर्मे देहि महीनां गवां महीनां पयोषि गवां पयोषि हे नवनीत त्वं गवां पयोषि वर्चोदासि नवनीतलेपनेन पुरुषस्य यजमानस्य कान्तिः वर्धते तेजो वर्धते वर्चः वर्धते तस्माद् वर्चो मे देहि व्रतस्य पुनः व्रतस्य इति इन्द्रो व्रतम् आहत अक्षिणी अनक्ति अनेन प्रकारेण तत्र पठनीयः वृत्रस्यासिकनीनकश्चक्षुर्दासि अंजनं नेत्रमध्ये अंजन इत्यस्य लेपनं भवति तस्मात् अनक्ति तत्र सूत्रं तु पठितं वर्तते यत् अतो मे मह्यं वर्चो देहि यत्र वा इत्यादि यथा च इन्द्रो व्रत्रम् आहन्तस्य कनीनिका परावतत् तद्देवानाम् अंजनम् अभवत् यदा वृत्रस्य वधो जातः तस्य वृत्रस्य शरीरात् नेत्रगोलकं पतितं तत् नेत्रगोत्रगोलकं देवानां कृते अंजनं जातं देवाञ्जनं तस्यैव अंजनस्य ग्रहणं भवति तस्मात् तत्र पठनीयो मन्त्रः
जवृत्रस्यासि कनीनकश्चक्षुर्दा असे चक्षुर्मे देहि नेत्रज्योतिः वर्धते अनेन अंजनलेपनेन तस्मात् पुरा कालात् अयं संस्कारः वर्तते। चित्पतिर्मा पुनाति वाक्पतिर्मा पुनातु अनेन मंत्रेण पवित्रीकरणं भवति। कुशपवित्रैः त्रिः पुनाति। चित्पतिर्मा पुनाति वाक्पतिर्मा पुनातु देवो मा सविता पुनातु अच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः। अनेन मंत्रेण समग्रस्य शरीरस्य गात्रस्य पावनत्वं जायते। अयं भावः वाचः शुद्धिर्भवति। संपूर्णस्य गात्रस्य संपूर्णे गात्रे शरीरे शरीरावयवे वा यत्किंचित् न्यूनाधिकं वर्तते तस्य समग्रस्य अपाकरणं जायते। तस्मात् अत्र अनेन मंत्रेण शुद्धीकरणं कर्तव्यम्। आवो देवास ईमहे ईमहे आवो देवास ईमहे वामं प्रयत्यध्वरे। ईमहे इति याचति कर्म याचति कर्म याचति कर्मसु पठितः विकर्मकः ईमहे। आवो देवाः हे देवाः देवाः ईमहे प्रवर्तम अस्मिन् यज्ञे याचनं कुर्मः। अध्वरे अस्मदीय यज्ञे प्रयति प्रवर्तमाने। स्वाहा यज्ञं मनसः स्वाहोरोरन्तरिक्षात् स्वाहा। स्वाहा शब्दस्य कः अर्थः? पाणिनेः एकं सूत्रं वर्तते नमः स्वस्ति स्वाहा स्वधा अलम बसत् योगाच्च एभिर्योगे चतुर्थी स्यात्। एभिर्योगे चतुर्थी स्यात् नमः स्वस्ति स्वाहा स्वधा अलम बसत् योगाच्च। स्वाहा शब्द योगे चतुर्थी भवति। स्वाहा यज्ञं मनसः। अत्र स्वाहा शब्द सुष्ठु शोभन प्रकारेण देवानां कृते स्वाहा सुहूतम अस्तु इति अभिप्रायः निपातः वर्तते। स्वाहा शब्दः निपातः। निपातस्य अनेकार्थत्वात् कथं ज्ञायते? निरुक्ते निपात प्रकरणे किं पठितं? यत् अनेकेषु अर्थेषु निपतन्तीति निपाताः। अनेकार्थवाचकाः इमे निपाताः भवन्ति। तेषु एकः निपातः स्वाहा वर्तते। अनेकार्थत्वात् एकैकस्य निपातस्य अनेके अर्थाः कल्पिताः शास्त्रादौ प्राप्यन्ते ते अर्थाः। तस्मात् उचिता अर्थाः ब्राह्मणानुसारेण ग्राह्याः। अत्र महीधरः सारल्येन कृपया लिखति। किं लेखयामास महीधरो भगवान् महीधराचार्यः यत् स्वाहा शब्दस्य बन्धो अनेके अर्थाः भवन्ति निपातत्वात्। तस्मात् अत्र मन्त्रेऽस्मिन् प्रकरणे ब्राह्मणग्रन्थे ये अर्थाः स्वीकृताः कल्पिताः निरूपिताः त एव अर्थाः अस्माभिः कल्पनीयाः साधनीयाः साध्याः। तथा हि यथा स्वाहा यज्ञं मनसः। मनसः इति पंचमी तृतीयार्थे पंचमी। मनसा स्वाहा यज्ञं मनसा। मनसा यज्ञं स्वाहा चित्तेन यज्ञम् अभिगच्छामि। अत्र स्वाहा शब्दः गत्यर्थकः। अतः स्वाहा अभिगमनार्थकः। स्वाहोरन्तरिक्षात् उरो विस्तीर्ण्य अंतरिक्ष स्वाहा यज्ञ आश्रितः। अत्र पृथक अर्थः। अतः स्वाहा द्यावा यज्ञान्त प्रभृति स्वाहा द्यावा पृथिवीभ्यां द्यावा पृथिव्यो स्वाहा यज्ञश्रितः लोकत्रव्यापी यज्ञः। स्वाहा वातादारभे वाताद् वायुप्रसादात् स्वाहा यज्ञम् आरभे प्रवर्तयामि। वायो सर्वकर्म प्रवर्तकत्वात् स्वाहा यज्ञ एव सिद्धः। अर्थात स्वाहा शब्दः समग्रस्य यज्ञस्य वाचकः वर्तते। अयं भावः यज्ञे सर्वत्र स्वाहा शब्दस्य प्रयोगः अत्र अस्मिन् मन्त्रे प्रकारान्तरेण
कृतः वर्तते। आकुत्ये प्रयुजे गणये स्वाहा, मेधाये मग्नसे गणये स्वाहा, दीक्षाये तपसे गणये स्वाहा, सरस्वती पूषणे गणये स्वाहा। अत्र आकुतिः किम्? आकुतिः मानसिकः संकल्पः। आकुतिः आकुत्ये प्रयोजने आकुतिः प्रयत्नः आत्मनः धर्मः। आत्मनः धर्मः इति उद्भटाचार्यो ब्रवीति। आकुतिः आत्मनः धर्मः। आकुतिः मनसः प्रेरणाय भवति। मनसः प्रेरणाय आकुतिः आत्मनः धर्मः। आकुतिः प्रयुङ्क्ते इति अग्नये स्वाहा। मेधाये मनसे मेधालक्षणाय मनोलक्षणाय अग्नये स्वाहा। अनेन प्रकारेण अनेके मंत्राः तथा विधाः। अनन्तरं कृष्णजिनस्य कृष्णमृगस्य चर्मण उपयोगो भवति। हविर्यागेऽपि हविषः खण्डनं तदा यदा क्रियते तदा इदानीं ऋक्सामयोः शिल्पे स्थस्ते वामारभेते मापातमासयज्ञस्य दृशोयज्ञस्योद्रसः। अयं भावः ऋक्सामयोः शिल्पे स्थस्ते। मृगचर्म मध्ये तो कलाकृतिः भवति। सूक्ष्मेण दर्शनेन तस्याः कलाकृतेः दर्शनं भवति, कर्तुं शक्यते। तत्र कदाचित् तो शुक्ला रेखा भवति, कदाचित् कृष्णा भवति। तो शुक्ल कृष्णयोर्मध्ये या रेखा वर्तते तस्याः रेखायाः स्पर्शनं कृत्वा पठनीयो मन्त्रः ऋक्सामयोः शिल्पे स्थस्ति। शिल्पः शिल्पे ऋक्सां शिल्प किं भवति? किं नाम शिल्पं? तो सत्पथ ब्राह्मणं वदति यद वै प्रतिरूपं तच्छिल्पं, यद वै प्रतिरूपं तच्छिल्पं, प्रतिरूपं शिल्पं शिल्पं भवति। अतः ऋक्सामयोः प्रतिशिल्पं स्वरूपं वर्तते मृगचर्म। शर्मासि शर्म में गच्छ, शर्मासि चरमासि। शर्म इति सुखनाम, अपरोक्षनाम च वर्तते। प्रोक्षप्रिया हि देवाः। तस्मात् पुराकाले शर्म इति चर्म आसीत्, परन्तु चर्म इति कथनेन लौकिकः प्रयोगः, शर्म इति कथनेन वैदिक प्रयोगः, दैव प्रयोगः। तस्मात् शर्मासि शर्म सुखकारिकासि। शर्म में देहि यच्छ, शर्म सुखम में प्रयच्छ। ऊर्गस्याङ्गिरस्यूर्णं मृदा। अनेन मंत्रेण मेखलायाः बन्धनं भवति। मेखला बन्धनं कटिप्रदेशे मेखलायाः बध्नीते वेणीं त्रिवृतं। हे मेखले त्वम् आङ्गिरसि ऊर्गस्याङ्गिरस्यूर्णं मृदा ऊर्जं मे देहि। ऊर्णं यथा ऊर्णं भवति सुकोमलं तद्वदेव। तो मूंज निर्मिता मेखला यत् वर्तते तस्याः प्रार्थनायाम् अयं पठनीयो मंत्रः सोमस्य निबीरसि। निबि किं? निबि ग्रंथिः मूलाग्रयोः एकीकरणेन ग्रंथि विशेषः निबि उच्यते। मूलाग्रयोः ग्रंथिकरणेन एकीकरणेन ग्रंथि विशेषः निबि उच्यते। शर्मासि शर्म यजमानस्य इन्द्रस्य। पुनश्च तत्र अस्मिन्नेव मंत्रे सोमयागे तो कंडूयनाय कृष्णमृगस्य शृंग भवति। शृंगः श्रयतेर्वा शयनातेर्वा श्रीनातेर्वा आश्रयनाद्वा शृंग। तो शृंग इत्यस्य प्रयोगो भवति। बन्धनं क्रियते तत्र कि कथं? यदि चे यजमानस्य शरीरे कुत्रापि कंडूयनं जायते तत्र सद्य नखाभ्यां नखैः कंडूयनं कर्तुं न शक्यते। तस्मात् तेन
श्रृंगेन श्रृंगमाध्यमेन तत्स्पर्शमात्रः स्पर्शनं कंडूयन प्रदेशस्य स्पर्शनं क्रियते कथम जेन रक्तस्रावो न भवेत् केवलं शांति ही तस्मात् तस्य बंधनं भवति। व्रतं कृणुता अग्निर्ब्रह्माग्निर्यज्ञो वनस्पतिर्यज्ञीयः देवीं धियं मनावहे। व्रतं कृणुता इति जलस्य प्रार्थनायां पठितोऽयं मन्त्रः स्वात्राः पीता भवत जूयमापो अस्माकमन्तरोदर सुसेवाः। जलम कीदृशं भवेत् जज्जलं पीते सति पाने सति सद्य एव यजमानस्य शरीरे तो सुखप्रदं भवति तज्जलं भवेत्। जोयं स्वात्तं क्षिप्रमेव परिणामाः क्षिप्रपरिणामः प्रीता भवत अस्माकं। पुनः सुसेवाः शरीर मध्ये यथा जलपानात् कश्चित् रोगो न उत्पद्यते तस्मात् तादृशः कश्चित् व्यवहारः भवेत्। स्वात्राः पीता इयं ते जज्ञिया तनुरपो मुञ्चामि न प्रजाम्। अयं विशिष्टः मन्त्रः कश्चित् अनेन मूत्रत्यागो भवति। मूत्रत्यागस्थले किं क्रियते तो लोष्ठस्य ग्रहणं लोष्ठ तत्र प्रक्षिप्यति लोष्ठमध्येन इतस्ततः तस्य स्रावः न भवेत्। तस्मात् लोष्ठं स्थापयित्वा क्षिप्त्वा तत्र त्यागः। अस्य मन्त्रस्य भावः अद्यतनीयानां जनानां कृते विशेषेण प्रासंगिकः प्रतिभाति। मनुष्यस्य शरीरे यद् वीर्यं भवति यत् शुक्रं भवति तस्य कः अर्थः किं सामर्थ्यं वेदे किं महत्त्वं तद् अनेन मंत्रभागेन प्रोक्तम्। आचरणस्य संरक्षणं कथं भवति। इयं ते जज्ञिया तनु इयं लोष्ठ या लोष्ठ वर्तते लोष्ठम आदत्ते तो जज्ञिया तनु जज्ञ संबंधिनी तनु वर्तते मृत्तिकायाः भागः वर्तते तस्मात् जज्ञिया तनु। अतः अहम यजमानः अपो मुञ्चामि मूत्रत्यागं सामान्येन करोमि मलत्यागं करोमि। जलस्य यत् दूषितं जलं वर्तते तज्जलं त्यक्ष्यामि त्यागं करिष्यामि करोमि। न प्रजाम् इत्युक्ते किं न तत्र स्खलनं करोमि वीर्यत्यागं करोमि। शुक्रस्य त्यागः न विधीयते अपि तु दूषितस्य जलस्य त्यागः अनेन माध्यमेन भवति। तस्मात् इयं ते जज्ञिया तनुरपो मुञ्चामि न प्रजाम्। प्रजायाः कारणभूतं यत् शुक्रं वर्तते यद् वीर्यं वर्तते तन्न त्यजामि न प्रजाम्। अंगो मुचः स्वाहा कृताः। पुनः प्रार्थना अग्नेत्वम् अग्नेः प्रार्थना भवति। यज्ञशालायां रात्रौ यजमानः शयनं करोति तत्र पठनीयः अग्नेत्वं सुजाग्रीः वयगुं सुमन्दिखीमहि रक्षाणो अप्रयुच्छन् प्रबुधेनः पुनस्कृधे। यज्ञशालायां यदि कश्चित् सावधानो न भवति यजमानः मनुष्यः अस्ति मनुष्यधर्मेण असौ निश्चितं नूनमेव रात्रौ शयनं करिष्यति। तस्मात् तत्र भगवान् अग्निः यो हि सम्पूर्णस्य जगतः पालकः संरक्षकः तं प्रार्थयति हे अग्ने
त्वं सुजाग्रेहि सावधानेन अत्र जाग्रेहि जागरणं साधु जाग्रेहि सुष्ठु निद्रारहितो भव सुष्ठु निद्रारहितो भव वयं यजमानाः सुमन्दिसीमहि साधु स्वप्स्यामः वयं ये परिजनाः परिचराः मानुष्यभूताः यजमानस्य अन्वयः ते साधु स्वप्स्यामः तस्मात् निद्रारहितो त्वं भव सुजाग्रे पुनर्मनः पुनः उत्थाय पुनर्मनः पुनरायुर्म पुनरा आगन पुनः प्राणः अनेन मंत्रेण पुनः शरीरस्य संपूर्णस्य इंद्रियादीनां ग्रहणं भवति त्वमग्ने व्रतपा हे अग्ने त्वं व्रतपा व्रतमिति कर्म नाम व्रतस्य कर्मणः पालकोऽसि अतः एकाते शुक्रतनुरेतत् तत्र पठनीयः मन्त्रः आज्यस्य होमकाले पठनीयः तस्यास्ते सत्यसवसः एकः मन्त्रः तस्यास्ते सत्यसवसः प्रसवे तन्वो जन्त्रमसीय स्वाहा यन्त्र इति शब्दः इदानीं यन्त्र इत्युक्ते किं मशीन् इति भवति लोके भाषायां परन्तु अत्र वाचः प्रसवे अनुज्ञायां तस्यास्ते सत्यसवसः प्रसवे अनुज्ञायां वाचः वर्तमान अहम तन्वः शरीरस्य यन्त्रं नियमनं दार्ढ्यम् अस्य प्राप्नुयाम अयं सत्यं सबः यस्याः सत्यसवाः तस्याः सत्यसवः अवितथा अभ्यनुज्ञायाः सत्यसवसः अर्थात या वाक् भवति तां वाचं प्रार्थयति तब अनुज्ञायाम् अहं दृढ़त्वं प्राप्नोमि सामान्येन यस्य मनुष्यस्य वाणी मधुरा भवति न कर्कशा जायते न कदाचित् अपशब्दस्य भाषणं करोति अवश्यमेव तस्य सम्पूर्णं गात्रं सुदृढं भवति तस्य मनसः चाञ्चल्यं दूरी जायते अपाकरणं स्वयमेव भवति तस्मात् चिदसि मनोसि धीरसि दक्षिणासि एकत्र वर्तते भूमिदानात् परो नास्ति विद्यानात् दानं ततोऽधिकं स्मृतिः वदति यत् त्वं दक्षिणासि गवां प्रार्थना वर्तते सोमक्रयण काले किं कथयति भूमिदानात् परम नास्ति विद्यादानं ततोऽधिकम् भूमिदानं श्रेष्ठं दानं मन्यते परन्तु विद्यादानं ततः अपि विशिष्टतरं दानम् इति ज्ञातव्यं भवति देवेषु अनुत्वा माता गवां प्रार्थना अनेन अनया गवा अनया वत्सतर्या तो सोमस्य क्रयणं भवति तस्मात् अनुत्वा माता मन्यतामनुपितानुभ्राता सगर्भ्योऽनुसखायः सखासयूथ्यः वस्व्यस्य दितिरसि अदित्यास्त्वामूर्धन्यजिघर्मि देवयजने समख्या देव्या धिया अनेके मंत्राः एकते गायत्रो भाग इति मे सोमाय ब्रूता देखते तिष्ठुवो भाग इति मे सोमाय ब्रूता अध्वर्युः तो सोमं प्रार्थयति अभित्यं देव सविता शुक्रं त्वा शुक्रेण अत्र अनेन मंत्रेणापि क्रयणं भवति शुक्रं त्वा शुक्रेण सोमक्रयणस्य पठनीयो मंत्रः शुक्रं त्वा शुक्रेण क्रीणामि चंद्रेण चंद्रं चंद्रेणामृतम् अमृतेन सगमेते गौरस्मेते चंद्राणि तपसस्तनूरसि प्रजापतिर्वर्णः परमेन पशुना क्रियसे सस्तपोखं पुखेयं परमेन पशुना अर्थात गवा परमं पशुना उत्कृष्टेन पशुना क्रीणामि क्रयणं करोमि मित्रो न एहि सुमित्रध अर्थात अयं सोमः अस्माकं गृहे अस्माकं यजमानस्य गृहे मित्रसखावत् गृहं प्रविशति सभ्येन अजाम्
अदायः अपि तत्र तो क्रयणे दशभिः द्रव्यैः सोमस्य क्रयणं न दशभिः द्रव्यैः सोमस्य क्रयणं प्रोक्तम्। पुनश्च सोमं कृत्वा परिमाग्ने दुश्चरितात् बाधस्व मा सुचरिते भज। हे अग्ने दुष्कृतात् मां रक्ष। मनुष्यस्य आचरणं यदि संरक्षितं भवति तर्हि सर्वं संरक्षितं सुरक्षितं वर्तते। तस्मात् हे अग्नि साक्षात् परिमाग्ने दुश्चरितात् बाधस्व मा सुचरिते भज। शुभ कर्मणि शुभे कर्मणि मम प्रवेशः स्यात्। न कदापि कदाचित् अपि दुष्कर्मसु मदीया प्रवृत्ति भवेत्। प्रतिपन्थामपद्महि स्वस्तिगामनेह सम्माजेन विश्वाः परिद्विखो वृणक्ति विन्दते वसु इति। शीर्षनि सोमं कृत्वा पाणिमन्तर्धाय शीर्षनि सोमं कृत्वा ततः गच्छति। अदिष्ट कृष्णाजिन मृगचर्म पुनः मृगचर्मस्य कृते चर्मणः कृते आदित्यास्त्वगस्यादित्ये सद आसीद। अस्तवनाद्यां ब्रखवो अन्तरिक्षं वने खुभ्यन्तरिक्षम्। अत्र अनेन मन्त्रेण वरुणस्य प्रार्थना भवति। वने खुभ्यन्तरिक्षं तथा न बाधमर्वस्सु पयौश्रियासु। अयं वरुणः किं कृतवान्, किमस्य वैशिष्ट्यं, कथं वरुणं प्रार्थयति। वनेषु अंतरिक्षं तथा न वनेषु वृक्षेषु अंतरिक्षम् आकाशं तथा न विस्तारयामास। पुनश्च अर्वस्सु बाजम् अर्वस्सु अश्वेषु गतिं स्थापयामास। उश्रियासु गोषु पयः स्थापयामास। हृत्सु क्रतुं यजमानस्य हृदये यज्ञकर्म वरुणः तादृशः विशिष्टः कश्चित् वरुणः भगवान् वरुणः वर्तते सत्यस्य पालकः। तथा सूर्यस्य चक्षुरारूढाग्नेयरक्षणः कनीनकं कृष्णाजिनं। हे कृष्णाजिनस्य प्रार्थना भवति अनेन मन्त्रेण। सूर्यस्य चक्षुरारोहाग्निरक्षणः कनीनकं। तथा च नमो मित्रस्य वरुणस्य चक्षसे महोदेवाय प्रतिपस्थाता अग्निसोम्यं पशुमादाय तिष्ठति। तत्र पठनी नमो मित्रस्य वरुणस्य। उपान्तिमः मन्त्रः वर्तते। वरुणस्योत्तम्भनमसि वरुणस्य स्कम्भसर्जनीस्थो वरुणस्य ऋतसदनीयसि वरुणस्य ऋतसदनमसि वरुणस्य ऋतसदनमासीद। अनेन मन्त्रेण वरुणस्य किं तो समीपे अनः उपस्थाप्य उत्तम्भनेन उपस्तभनाति। अनः इति शकटम् उपस्थाप्य तस्य शकटस्य प्रार्थनायां वरुणस्य उत्तम्भनम् असि। हे काश त्वं वरुणस्य उत्तम्भनं वस्त्रबद्धस्य सोमस्य उन्नमनं भवसि न तु शकटस्य। तस्मात् जाते धामानि हविखा। अन्तिमः मन्त्रः जाते धामानि हविखा जजन्ति ताते विश्वा परिभूरस्तु यज्ञं गयस्फानः प्रतरनः सुवीरो वीरः प्रतरा सोमा दुर्जान्न। अयम् अन्तिमः मन्त्रः सोमं प्रवेशयन् वाचयति। जाते धामानि हविखा जजन्ति। जाते सोमि तिष्ठभिः सोम। जाते धामानि त्रयाणि भवन्ति। पूर्वमिव धामानि नामानि स्थानानि जन्मानि इति त्रयाणि भवन्ति। यानि तव सम्बन्धामानि नामानि हविखा जलन्ति ज्येष्ठारः यज्ञकर्तारः यानि जलन्ति ताते विश्वाः तानि सर्वाणि परिभूः भवति परितः भवतीति परिसर्वतः भवित्रीनि अस्तु इति गयस्फानः। अनेन प्रकारेण चतुर्थे अध्याये अनेके विषयाः अनेके मन्त्राः प्रामुख्येन
तो त्रिसप्तति सप्तत्रिंशत् मंत्राः सप्ताधिक त्रिंशत् 37 इति सप्तत्रिंशति मंत्राः पठिताः छात्रैः अवश्यमेव अस्य परीक्षायां निरूपणं कर्तव्यम्। ओम नमः शंभवाय च मयो भवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च।